श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 38 सर्गः। स तु कृत्वा सुवेलस्य मतिम् आरोहणं प्रति लक्ष्मणानुगतो रामः सुग्रीवम् इदमब्रवीत्। विभीषणं च धर्मज्ञम् अनुरक्तं निशाचरं मन्त्रज्ञं च विधिज्ञं च श्लक्ष्णया परया गिरा। सुवेलं साधु शैलेन्द्रम् इमं धातुशतैश्चितम् अध्यारोहामहे सर्वे वत्स्यामोऽत्र निशामिमाम्। लङ्कां चालोकयिष्यामः निलयं तस्य रक्षसः येन मे मरणान्ताय हृता भार्या दुरात्मना। येन धर्मो न विज्ञातः न वृत्तं न कुलं तथा राक्षस्या नीचया बुद्ध्या येन तद्गर्हितं कृतम्। तस्मिन् मे वर्तते रोषः कीर्तिते राक्षसाधमे यस्यापराधान्नीचस्य वधं द्रक्ष्यामि रक्षसाम्। एको हि कुरुते पापं कालपाशवशं गतः नीचेनात्मापचारेण कुलं तेन विनश्यति। एवं सम्मन्त्रयन्नेव सक्रोधो रावणं प्रति रामः सुवेलं वासाय चित्रसानुम् उपारुहत्। पृष्ठतो लक्ष्मणश्चैनम् अन्वगच्छत् समाहितः सशरं चापमुद्यम्य सुमहद्विक्रमे रतः। तमन्वरोहत् सुग्रीवः सामात्यः स विभीषणः हनुमान् अंगदो नीलः मैन्दो द्विविध एव च। गजो गवाक्षो गवयः शरभो गन्धमादनः पनसः कुमुदश्चैव हरोरम्भश्च यूथपः जाम्बवांश्च सुषेणश्च वृषभश्च महामतिः दुर्मुखश्च महातेजाः तथा शतवलिः कपिः। एते चान्ये च बहवः वानराः शीघ्रगामिनः ते वायुवेगप्रवणाः तं गिरिं गिरिचारिणः अध्यारोहन्त शतशः सुवेलं यत्र राघवः। ते त्वदीर्घेण कालेन गिरिम् आरुह्य सर्वतः ददृशुः शिखरे तस्य विषक्तामिव खेपुरीम्। तां शुभां प्रवरद्वारां प्राकारपरिशोभितां लङ्कां राक्षससम्पूर्णां ददृशुः हरियूथपाः। प्राकारचयसंस्थैश्च तदा नीलैर्निशाचरैः ददृशुस्ते हरिश्रेष्ठाः प्राकारम् अपरं कृतम्। ते दृष्ट्वा वानराः सर्वे राक्षसान् युद्धकाङ्क्षिणः
मुमुचुर्विविधान्नादान् तत्र रामस्य पश्यतः ततोऽस्तमगमत्सूर्यः सन्ध्यया प्रतिरञ्जितः पूर्णचन्द्रप्रदीप्ता च क्षपा समभिवर्तते ततः स रामो हरिवाहिनीपतिः विभीषणेन प्रतिनन्द्य सत्कृतः स लक्ष्मणो यूथपयूथसंवृतः सुवेलपृष्ठे न्यवसद्यथा सुखम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 38 सर्गः।